ओम श्री गणेशाय नमः। अथ श्री महाविष्णु स्तोत्र। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगद स्वर सत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे काम जनक सर्व काम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्तांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन
स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखम् कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यम् श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुच्चुरवृषा कपिम् श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो किल मन्त्रगम्य तस्मादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य पश्चास्वरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितसंसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यो देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रम् भणितं त्रिपुरारिणा पठनाश्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुकवचस्तोत्रम् विनियोगः ॐ अस्य श्रीविष्णुकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ पूर्वतो मां हरिः पातो पाश्चात् श्रीः सदक्षिणे
श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं य पठे शुद्धः सर्वत्र विजयी भवेत् हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकाम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव
कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो किलमन्त्रगम्य तस्मादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य पश्चास्वरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितसंसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यो देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे
इति नारायणस्तोत्रम् भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्री विष्णु कवच स्तोत्र विनियोगः। ओम अस्य श्री विष्णु कवच स्तोत्र मंत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं य पठे शुद्धः सर्वत्र विजयी भवेत्। हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकाम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्तांगं तस्मै नृहरये नमः वामनं रूपमास्थाय
त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो किल मन्त्रगम्य तस्मादिनारायणो
यणदेवमीडे निःश्वासभूता निगमालिरस्य पश्चास्वरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रित संसृतिपारमेति विधेर्विधानं न यत्र किंचित तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यो देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनाश्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्री विष्णु कवच स्तोत्र विनियोगः। ओम अस्य श्री विष्णु कवच स्तोत्र मंत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्री विष्णु कवचम्
सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले स्यात् परश्चाक्षरं परं त्रिसन्ध्यं य पठे शुद्धः सर्वत्र विजयी भवेत्। ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वर सत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्व काम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्तांगं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगावातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य
गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखम् कथ्यतां तदसंशयम् नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यम् श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरुच्चुरवृषा कपिम् श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो किलमन्त्रगम्य तस्मादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य पश्चास्वरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितसंसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यो देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रम् भणितं त्रिपुरारिणा पठनाश्रवणात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्रीविष्णुकवचस्तोत्रम् विनियोगः ॐ अस्य श्रीविष्णुकवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं
नमामि विष्णुं शिरसा चतुर्भुज ओम पूर्वतो मां हरिः पातो पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगो विष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कंठम कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं य पठे शुद्धः सर्वत्र विजयी भवेत् हे गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं दद्रशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगद स्वरसत्कृताः जय विष्णो रमेशाद्य महापुरुष पूर्वज दैत्यारे कामजनक सर्वकाम फलप्रद महावराह गोविंद महायज्ञ स्वरूपक महाविष्णु ध्रुवेशाद्य जगदुत्पत्ति कारण मत्स्यावतारे वेदाना मुद्धाराधार रूपक सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जयाकूपार दैत्यारे सुरकार्य समर्पक अमृताप्ति करेशान कूर्म रूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै नृहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्त्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्त्य शिरश्छेदपटीयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यः पृथिवीशलाञ्छने भाराक्रान्तां महीं योऽसा उज्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसा निवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय
तस्मात् त्वं सर्वदुःखहृत जय भक्तार्तिनाशाय धृतं नारी जलात्मसु रूपं येन त्वया देव कोऽन्यस्त्वत्तोदयानिधिः इत्येवं देवदेवेशं स्तुत्वा स्त्रीपीतवाससं प्रणेमुर्भक्तिसहिताः साष्टाङ्गं विभुधर्षभाः तेषां स्तवं समाकर्ण्य देवः स्त्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयच्छे गदाधरः प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथ भवतां नाशयिष्यामि दुःखं परमदुस्सहं वृणध्वं च वरं मत्तो देवः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः य एतत् पठते स्तोत्रं कल्प उत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पृशेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामे तद्गृहं सुराः उपसर्गा न वेताला न ग्रहा ब्रह्म राक्षसाः न रोगा वातिकाः पैत्ताः श्लेष्म संभविनस्तथा नाकालमरणं तस्य कदापि च भविष्यति सन्ततश्चिरकालस्था भोगः सर्वे सुखादयः संभविष्यन्ति तन्मर्त्य गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठन्नृणां भुक्तिमुक्तेन दूरतः देवा भवत्स यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कार्योऽणुरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकसः प्रसन्नमनसः सर्वे पुनरोच्चुरवृषा कपिं श्रीनारायणस्तोत्रम् नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्तनेन नारायणोऽन्तर्यमनेन पुंसां तमादिनारायणदेवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दधारयोऽसौ परिपूर्णरूपस्तमादिनारायणदेवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददौ मुनिभ्यः मन्त्राधिदेवो खिलमन्त्रगम्य तस्मादिनारायणदेवमीडे निःश्वासभूता निगमालिरस्य पश्चास्वरूपा गमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायणदेवमीडे यस्याष्टवर्णं मनुराजमेकं समाश्रितं संसृतिपारमेति विधेर्विधानं न यत्र किञ्चित् तमादिनारायणदेवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पार्श्वद्वयादस्य च वक्षसश्च तमादिनारायणदेवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददौ सशेषान् निःशेषतः क्लेशनिवृत्तये सौ तमादिनारायणदेवमीडे गुरुर्गुरूणां वृषभो ऋषीणां यो देवदेवः
खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसौ तमादिनारायणदेवमीडे इति नारायणस्तोत्रम् भणितं त्रिपुरारिणा पठनात् सद्यो हृद्यां शुद्धिं प्रयच्छति। श्री विष्णु कवच स्तोत्र विनियोगः। ओम अस्य श्री विष्णु कवच स्तोत्र मंत्रस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः श्रीमन्नारायणो देवता श्रीमन्नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सांगं कौस्तुभोद्भासितांगं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशंखचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। ॐ पूर्वतो मां हरिः पातु पाश्चात् श्रीः सदक्षिणे श्रीकृष्ण उत्तरे पातु श्रीगोविष्णुश्च सर्वशः ऊर्ध्वं मे नन्दिनी पातु अधस्तात् शार्ङ्गभृत् सदा पादौ पातु सरोजाङ्गे अङ्गे पातु जनार्दनः जानुनी मे जगन्नाथः ऊरो पातु त्रिविक्रमः गुह्यं पातु हृषीकेशः पृष्ठं पातु ममाव्ययः पातु नाभिं ममानन्तः कुक्षिं राक्षसमर्दनः दामोदरो मे हृदयं वक्ष्यः पातु नृकेसरी करौ मे कालियारातिः भुजौ भक्तार्तिभञ्जनः कण्ठं कालाम्बुदश्यामः स्कन्धौ मे कंसमर्दनः नारायणो मे व्यान्नासां कर्णौ मे च प्रभञ्जनः कपालं पातु वैकुण्ठः जिह्वां पातु दयानिधिः आस्यं दशास्य हन्ताव्यात् नेत्रे मे पद्मलोचनः भ्रुवौ मे पातु भूमा च ललाटं मे सदाच्युतः मुखं मे पातु गोविन्दः शिखां गरुडवाहनः मां शेषशायी सर्वेभ्यो व्याधिभ्यो भक्तवत्सलः पिशाचाग्निज्वरेभ्यो माम् आपद्भ्यो वतु माधवः सर्वेभ्यो दुरितेभ्यश्च पातु मां पुरुषोत्तमः। इदं श्रीविष्णुकवचं सर्वमङ्गलदायकं सर्वरोगप्रशमनं सर्वशत्रुविनाशनम् एवं जजाप तत्काले शात्परश्चाक्षरं परं त्रिसन्ध्यं य पठे शुद्धः सर्वत्र विजयी भवेत्।